ओम श्री गुरुभ्यो नमः। हरि ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ पञ्चमस्कन्धः। विंशतितमं दशकम्। ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजा दुदितो हि नाभिः त्वां दृष्टवान्निष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोददाबर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्ऋषभाभिदानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकीभृतिराजभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जना भवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन द्व्यधतासु वर्षम् जितेन्द्रदत्तां जितेन्द्रदत्तां कमनीं जयन्तीम् अतो अतोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषान् क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार्य कृत्स्नां महीमहीनात्मरसाभिलीनः शयुवृतङ्गो मृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्घः कुटकाचले त्वं तापान् ममापाकुर्वात नाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकविंशतितमं दशकम् जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संशये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोर्भिर्ऋषिभिः परिणूयमानम्
कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्ग उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदन्नरहरिं भगवन् भवन्तं वर्षे प्रतीचि ललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे त्वद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंश्राग्र घृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुति यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतिरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्यगो योगननुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्ष्येर्करूपमहिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनां निवह्निरूपं क्रौञ्चेम्बुरूममथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्वभयवेशभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासु रुन्धिनरकं मम सिन्धु शायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं एकविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।